नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 39तमः श्लोकः अहमत्र पठामि। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। अस्य श्लोकस्य पदच्छेदः आश्चर्यवत् पश्यति कश्चित् येनम् आश्चर्यवत् वदन्ति तथा एव च अन्यः आश्चर्यवत् च येनम् अन्यः शृणोति श्रुत्वा अपि येनं वेद न च एव कश्चित्। अथ अन्वयः कश्चित् येनम् आश्चर्यवत् पश्यति तथा एव अन्यः आश्चर्यवत् वदति अन्यः च येनम् आश्चर्यवत् शृणोति श्रुत्वा कश्चित् अपि न वेद एव। अनन्तरं श्लोकस्य अस्य सारांशः कश्चित् आत्मानमेनम् आश्चर्यवस्तुः इव पश्यति अपरः आत्मानम् आश्चर्यवस्तुवत् ब्रवीति इतरः आत्मानम् आश्चर्यवस्तुवत् शृणोति च श्रुत्वा दृष्ट्वा उक्त्वा अपि कोऽपि सूक्ष्मतया आत्मानं न जानाति। धन्यवादः।